शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्तस्य ज्ञानाञ्जनशलाकया चक्षुरन्मीलितं तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। विधेः सायन्तनस्यान्ते सतदर्शतपोनिधिम् विधेः सायन्तनस्यान्ते सतदर्शतपोनिधिम् विधेः सायन्तनस्यान्ते सतदर्शतपोनिधिम् अन्वासितमरुन्धत्या स्वाहये वहविर्भुजम् अन्वासितमरुन्धत्या स्वाहयेव हविर्भुजम् अन्वासितमरुन्धत्या स्वाहयेव हविर्भुजम् विधेः सायन्तनस्यान्ते सायन्तनस्य अन्ते सः ददर्श तपोनिधिम् अन्वासितम् अरुन्धत्या स्वाहया इव हविः भुजम् हविर्भुजम् ददर्श कः ददर्श सः ददर्श सः कं ददर्श सः तपोनिधिं ददर्श कदा कथं भूतं हविर्भुज तपोनिधिं कथं भूतं तपोनिधिं विधेः तपोनिधिं कथं भूतं समास्मि अवोर्ड विशेषणम् सायन्तनस्य तपोनिधिं कथं भूतं तपोनिधिं ददर्श तपोनिधि कथं भूतः अन्वासितं कया सह कया अरुन्धत्या कमिव हविर्भुजम् इव कया हविर्भुजमिव स्वाहया हविर्भुजमिव कदा सायन्तनस्य अन्ते विधेः अन्ते कदा अन्ते अन्ते कस्य अन्ते सायन्तनस्य अन्ते विधेः अन्ते कथं भूतस्य विधेः सायन्तनस्य grazie எல்லாமே தப்பா सः सायन्तनस्य विधेः अन्ते अरुन्धत्या सायन्तनस्य विधेः अन्ते स्वाहया हविर्भुजमिव अरुन्धत्या अन्वासितं तपोनिधिं ददर्श
सः सायन्तनस्य विधेः अन्ते हविर्भुजं स्वाहया हविर्भुजमिव अरुन्धत्या अन्वासितं तपोनिधिं ददर्श. So they got down the chariot. So then Dilipa तर्हि सः नाम दिलीपः तपोनिधिं नाम कुत्र आगतवन्तौ इमौ कस्य आश्रमम् आगतवन्तौ वसिष्ठस्य आश्रमं तर्हि तत्र वसिष्ठं ददर्श दृष्टवान् वसिष्ठः कथमासीत् इत्युक्तौ सः कदा दृष्टवान् वसिष्ठस्य इत्युक्तौ वसिष्ठः सायन्तनस्य विधेः अन्ते ददर्श नाम सायङ्कालीनं यत् कर्म सन्ध्यावन्दन होमादिकं भवति खलु होमजपादिकं यत् सायङ्कालीनम् अस्ति तस्य अन्ते तत् समाप्त्युत्तरं सः वसिष्ठं तपोनिधिं ददर्श. तपोनिधिः नाम तपसां निधिः नाम कर्मणः इत्यर्थः. कर्म सन्ध्यावन्दनम् अनन्तरम् एते अग्निहोत्रिणः भवन्ति इत्यतः अग्निहोत्रं भवति. सन्ध्यावन्दनस्य अङ्गतया जपः भवति, तदुत्तरमपि जपः भवति. तर्हि तत् सर्वं जपतपादिकं सायङ्कालीनं यत् अस्ति तत् सर्वं कर्म विधिः इति उच्यते. तर्हि तस्य विधेः अन्ते तत् परिसमाप्य दृष्टवान् इति. सः तपोनिधिः नाम वसिष्ठः अस्ति. सः कथमस्ति इत्युक्तौ अरुन्धत्या अन्वासितं नाम अरुन्धत्या सह उपविष्टः आसीत्. अरुन्धती वसिष्ठेन सह पार्श्वे अस्ति. अरुन्धती वसिष्ठस्य पत्नी. तर्हि अरुन्धत्या सह उपविष्टः अस्ति इति. कथमस्ति इत्युक्तौ स्वाहया हविर्भुजमिव. यथा स्वाहादेवी इत्युच्यते ज्ञायते खलु. अग्निदेवतायाः हविर्भुजः नामकं हविर्भुक् नामकः अग्निः अग्निदेवता. अग्निदेवतायाः पत्नी भवति स्वाहा. यथा हविर्भुजः स्वाहया सह उपविष्टो भवति तद्वत् स्वाहा सदृशी इयम् अरुन्धती. तर्हि अनया अरुन्धत्या सह अन्वासितम् उपविष्टं तपोनिधिं सह वसिष्ठं ददर्श इति. अत्र द्वौ विशेषौ वर्तेते. एकमुक्तम् अन्ते ददर्श इति. So why it is only after completing his evening rituals? It is not that he has arrived only after completion of Vasishtha's rituals. It could have been that while Vasishtha was performing his evening rituals, he may have come. But even though he could be a king, but Vasishtha cannot come in between performing his rituals. Because there is a nishedha. Samit pushpa kushag nyambu mrudannaksha anna akshata panikaha japam homancha kurvanaha nabhivadyo dvijo bhavet. So abhivadyo dvijo bhavet. So samit pushpa kusha agni ambu mrit anna akshata. So samit is what? Samit, you know samit. Pushpa, flowers. Kusha is darbha. Agni. Ambu is water. Mrit. Mrit is what? Mud. Akshata, anna. Anna is some food. Akshata. When you are having akshatas. So when a brahmana, dvija, when a dvija is having
any one of these in his hands, okay, or japam homam chakurvanaha, okay, having any one of these things in his hands, and if he is performing japa or homa, he should not do namaskara to anyone, dropping them in between. So while doing japa or homa, you can have samit, pushpa, darbha, agni, water, mud or akshata in your hand. While performing either it is japa or homa, these japa essentially does not only mean mantra japa. It could be even mantra japa. I mean, not only this, chanting the same mantra. It could be chanting a mantra as part of some homa also. Okay. So recitation of any mantra as part of some karma, some ritual. He should not stop that in between and do namaskara to someone, because for him it is first he has to complete his ritual. So that is why Vasishtha, even though king came in between while he was performing his evening rituals, but he did not come by and then and did his namaskara or saw him welcoming him, but he completed his ritual, he's completed his japa or homa, whatever he was doing, and then he has seen the king. This is one this thing. And Arundhatya Anvasitam. So he was sitting along with Arundhati. Okay, is what is said. So normally there could be, as Vidhehe Sayantanasya Ante, you may feel that as a Grihastha, while you do any ritual, you need to have your wife beside you. So we may understand that as a part of ritual, maybe Arundhati was sitting beside him. But that is not intended here. So it is part of Pativrata Dharma, that staying along with Pati is a Pativrata Dharma. Pativrata is, Pativrata. Patireva Vratam. So who is a Pativrata? A Pativrata is a woman for whom only her husband is God. Savitri. Whatever it could be. So no one is beyond her Pati. That is her Vratam. Anyone, even God may come. But for her, above God is her Pati. So that is Pativrata. Having that kind of a Vratam is Pativrata. Whoever has that kind of a Vratam is Pativrata. And part of Pativrata Dharma is staying with Pati. So as part of her Pativrata Dharma, Arundhati was along with Vasishtha. Agatam. Tarihi Saha Dilipaha Sayankalinasya Karmanaha Ante Karmacharanasya Ante Arundhatya Saha Upavishtam Swahaya Saha Swahadevya Saha Upavishtam Agnimiva Drishyamanam Taponidhim Vasishtham Saha Dilipaha Dadarsha Drishtavan. If Dilipa doesn't know the reason behind why Vasishtha Maharshi didn't greet him, he would be angry. So Dilipa could Dilipa also, is essentially a Dharmik Raja. He would so he also knows what Shastra says. So he is a well-informed Raja. That we know because of the introduction of the Ikshvaku Vamsha Rajas. So he is also he knows how rishis and others will have their lifestyle and etc.
विधेः ईकारान्त एवञ्च वदतु। इदं यद् अस्ति खलु समित् पुष्पकुशाग्न्यम्बुम् अम्बु मृदन्नाक्षपादिकः। एवं तर्हि तत्र यत् उदकम् अनन्तरम् अन्नं यद् उक्तं तत् केवलं यज्ञकरणवेलायाम् अथवा किञ्चित् विधिकरणवेलायां वा अन्यथा नाम सामान्यतया यत् उदकप्राशनसमये पश्यतु, अन्नादीनां ग्रहणे तु सामान्यतया अपि ग्रहीतुं शक्यते। एवं नाम तत्र तस्मिन्नपि अभिवादनं तत्रापि अभिवादनं तस्मिन् न कर्तव्यं, नैव क्रियते खलु। एवं विधेः इकारान्त पुंलिंग विधिशब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं सायन्तनस्य अकारान्त पुंलिंग सायन्तन शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं अन्ते अकारान्त पुंलिंग सायन्तन शब्दस्य सप्तमी विभक्ति अंतशब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपं सह दकारान्त पुंलिंग तत्शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं ददर्श दृशिर्प्रेक्षणे धातोः लिट् लिट् लकारे प्रथम पुरुष एकवचनान्तं रूपं तपोनिधिं इकारान्त पुंलिंग तपोनिधि शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं अन्वासितं अकारान्त पुंलिंग अन्वासित शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं अरुन्धत्या इकारान्त स्त्रीलिंग अरुन्धती शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं स्वाहया आकारान्त स्त्रीलिंग स्वाहा शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं इव अव्ययपदं हविर्भुजं अकारान्त पुंलिंग हविर्भुज सॉरी जकारान्त पुंलिंग हविर्भुज शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं तपसां निधिः तपोनिधिः तं तपोनिधिं तपसां निधिः तपसः निधिः निधिः means what? A treasure of tapas. समास षष्ठी तत्पुरुष तपसः निधिः तपोनिधिः हविः भुङ्क्ते इति हविर्भुक्. Once recite this shloka. विधेः सायन्तनस्यान्ते सददर्श तपोनिधिम् अन्वासितमरुन्धत्या स्वाहा येव हविर्भुजम् स्वाहा येव हविर्भुजम् स्वाहा येव अन्वासितम् इति समस्तपदं वा? न अन्वासितम् इति कृदन्तं रूपम्. अनु इति आस धातुः आस उपवेशने आस धातुः अतः निष्पन्नं सुबन्तमेव रूपं तत्. नाम तस्याः पार्श्वे उपविष्टा इति वा? नाम उपविष्टया अरुन्धत्या इति अर्थम्. अथवा सहितया इत्यपि वक्तुं शक्यते. सहित अरुन्धती तस्य सह अस्ति तेन सह अस्ति. तयोर्जगृहतुः पादान् राजा राज्ञी च मागधी. तयोर्जगृहतुः पादान् राजा राज्ञी च मागधी. तयोर्जगृहतुः पादान् राजा राज्ञी च मागधी.
तौ गुरुर्गुरुपत्नी च प्रीत्या प्रतिननन्दतुः तौ गुरुर्गुरुर्पत् गुरुपत्नी गुरुपत् च तौ गुरुर्गुरुपत्नी च प्रीत्या प्रतिननन्दतुः तौ गुरुर्गुरुपत्नी च प्रीत्या प्रतिननन्दतुः तयोः जगृहतुः पादान् राजा राज्ञी च मागधी तौ गुरुः गुरुपत्नी च प्रीत्या प्रतिननन्दतुः प्रतिननन्दतुः जगृहतुः जगृहतुः गृहीतवन्तः गृहीतवन्तः कः जगृहतुः राजा जगृहतुः पान् जगृहतुः पादान् जगृहतुः कयोः पादान् जगृहतुः तयोः जगृहतुः काचकः मागधी राजा च मागधी राज्ञी राजा च जगृहतुः तयोः पादान् राजा मागधी राज्ञी राजा च तयोः पादान् जगृहतुः सेकेंड लाइन प्रतिननन्दतुः प्रतिननन्दतुः ओरे शब्द प्रतिननन्दतुः कौ प्रतिननन्दतुः तौ प्रतिननन्दतुः काचकश्च गुरुः गुरुपत्नी च प्रीत्या प्रतिननन्दतुः तर्हि मागधी राज्ञी सो सुदक्षिणा इज मगध देशाधिपतेः अपत्यं so she is the daughter of मगध देशाधिपति right so मागधी मगध देश राजपुत्री राज्ञी सुदक्षिणा राजा दिलीपश्च तयोः वसिष्ठ अरुन्धती वसिष्ठयोः पादान् जगृहतुः गृहीतवन्तः तौ च नाम गुरुर्गुरुपत्नी च वसिष्ठः अरुन्धती च प्रीत्या हर्षेण प्रतिननन्दतुः आशीर्वादादिभिः संभावयान् चक्रुः नाम आशीर्वादादिना तैः इदं पुनः so they have reciprocated with giving आशीर्वादाः so as the king and queen came they just they caught the that means they have done the pada namaskaras to those both Guru Dampati and reciprocatively Guru Dampati have with love they have again responded reciprocated is what तयोः दकारान्त पुंलिंग तच्छब्दस्य षष्ठी विभक्ति द्विवचनान्तं रूपं जगृहतुः ग्रह ग्रह धातोः लिटिव प्रथम द्विवचनान्तं
जग्राह जगृहतुः जगृहुः पादान् अकारान्त नपुंसकलिंग पादशब्दस्य पादः पादः अकारान्त पुंलिंग पादशब्दस्य द्वितीया विभक्ति बहुवचनान्तं रूपम्. If it was Napumsakalinga, it would not have been Padan, it could have been Padani. Raja. नकारान्त पुंलिंग राजन् शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं. राज्ञी ईकारान्त स्त्रीलिंग राज्ञी शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं. च अव्ययपदं मागधी ईकारान्त स्त्रीलिंग मागधी शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं. तौ दकारान्त पुंलिंग तच्छब्दस्य प्रथमा विभक्ति द्विवचनान्तं रूपं. गुरुः उकारान्त पुंलिंग गुरु शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं. गुरुपत्नी ईकारान्त स्त्रीलिंग गुरुपत्नी शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं. च अव्ययपदं प्रीत्या इकारान्त स्त्रीलिंग इकारान्त स्त्रीलिंग प्रीति शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं. प्रतिनन्दतु I have to once check. Nanada nandatu I have to once see. I have to once check. आचार्य तत् नन्द समृद्धो इति धातुः अस्ति. नन्द इत्यस्ति वा? नन्द नाम टुनदी समृद्धौ इति अस्ति, तस्य नन्द धातोः इति. एवं प्रति उपसर्गपूर्वक टुनदी समृद्धौ इति धातुः. अस्मिन् आत्मनेपदे वा? न कुत्र? परोक्षे लिटि द्वितीयावचने. ननन्द ननन्दतुः ननन्दुः एवं टुनदी समृद्धौ. प्रतीत्युपसर्गपूर्वक टुनदी समृद्धौ इति धातोः लिटि प्रथमपुरुष द्विवचनान्तं रूपम्. Here only we have tau. Tau is an ekashesha. Sacha sacha tau. Tau dampati. So here sacha sacha tau. So this is ekashesha. There are no other. Guroho patni, guru patni. So the shashti. तयोर जगृहतुः पादान् राजा राज्ञी च मागधी तौ गुरुर्गुरुपत्नी च प्रीत्या प्रतिनन्दतुः. So whenever while doing the pronunciation ucharanam, when it is rikara, not repa, okay, jagruhatuhu, so there should not be jagruhatuhu, so we should not pronounce it with this thing, okay, stress. So it should be tayor jagruhatuh padan, okay, not tayoho jagruhatuh padan. If it is jagraha, where there is a repa, then again stress should be there. Jagraha. So this is part of pronunciation.